ॐ श्री सरस्वत्यै नमः। एकं एकं द्वे द्वे त्रीणि त्रीणि चत्वारि चत्वारि पञ्च पञ्च षट् षट् सप्त सप्त अष्ट अष्टौ अष्ट अष्टौ नव नव दश दश एकादश एकादश द्वादश द्वादश त्रयोदश त्रयोदश चतुर्दश चतुर्दश पञ्चदश पञ्चदश षोडश षोडश सप्तदश सप्तदश अष्टादश अष्टादश नवदश एकोनविंशतिः नवदश एकोनविंशतिः विंशतिः विंशतिः एकविंशतिः एकविंशतिः द्वाविंशतिः द्वाविंशतिः त्रयोविंशतिः त्रयोविंशतिः चतुर्विंशतिः चतुर्विंशतिः पञ्चविंशतिः पञ्चविंशतिः षड्विंशतिः षड्विंशतिः सप्तविंशतिः सप्तविंशतिः अष्टाविंशतिः अष्टाविंशतिः नवविंशतिः एकोनत्रिंशत् नवविंशतिः एकोनत्रिंशत् त्रिंशत् त्रिंशत् एकत्रिंशत् एकत्रिंशत् द्वात्रिंशत् द्वात्रिंशत् त्रयस्त्रिंशत् त्रयस्त्रिंशत् चतुस्त्रिंशत् चतुस्त्रिंशत् पञ्चत्रिंशत् पञ्चत्रिंशत् षट्त्रिंशत् षट्त्रिंशत् सप्तत्रिंशत् सप्तत्रिंशत् अष्टात्रिंशत् अष्टात्रिंशत् नवत्रिंशत् एकोनचत्वारिंशत् नवत्रिंशत् एकोनचत्वारिंशत् चत्वारिंशत् चत्वारिंशत् एकचत्वारिंशत् एकचत्वारिंशत् द्विचत्वारिंशत् द्विचत्वारिंशत् त्रिचत्वारिंशत् त्रिचत्वारिंशत् चतुश्चत्वारिंशत् चतुश्चत्वारिंशत् पञ्चचत्वारिंशत् पञ्चचत्वारिंशत् षट्चत्वारिंशत् षट्चत्वारिंशत् सप्तचत्वारिंशत् सप्तचत्वारिंशत् अष्टचत्वारिंशत् अष्टचत्वारिंशत् नवचत्वारिंशत् एकोनपञ्चाशत् नवचत्वारिंशत् एकोनपञ्चाशत् पञ्चाशत् पञ्चाशत् एकपञ्चाशत् एकपञ्चाशत् द्विपञ्चाशत् द्विपञ्चाशत् त्रिपञ्चाशत् त्रिपञ्चाशत् चतुःपञ्चाशत् चतुःपञ्चाशत् पञ्चपञ्चाशत् पञ्चपञ्चाशत् षट्पञ्चाशत् षट्पञ्चाशत् सप्तपञ्चाशत् सप्तपञ्चाशत् अष्टपञ्चाशत् अष्टपञ्चाशत् नवपञ्चाशत् एकोनषष्टिः नवपञ्चाशत् एकोनषष्टिः षष्टिः षष्टिः एकषष्टिः एकषष्टिः द्विषष्टिः द्विषष्टिः त्रिषष्टिः त्रिषष्टिः चतुःषष्टिः चतुःषष्टिः पञ्चषष्टिः पञ्चषष्टिः षट्षष्टिः षट्षष्टिः सप्तषष्टिः सप्तषष्टिः अष्टषष्टिः अष्टषष्टिः नवषष्टिः एकोनसप्ततिः नवषष्टिः एकोनसप्ततिः
सप्ततिः सप्ततिः एकसप्ततिः एकसप्ततिः द्विसप्ततिः द्विसप्ततिः त्रिसप्ततिः त्रिसप्ततिः चतुस्सप्ततिः चतुस्सप्ततिः पञ्चसप्ततिः पञ्चसप्ततिः षट्सप्ततिः षट्सप्ततिः सप्तसप्ततिः सप्तसप्ततिः अष्टसप्ततिः अष्टसप्ततिः नवसप्ततिः एकोनाशीतिः नवसप्ततिः एकोनशीतिः अशीतिः अशीतिः एकाशीतिः एकाशीतिः द्वयाशीतिः द्वयाशीतिः त्र्यशीतिः त्र्यशीतिः चतुरशीतिः चतुरशीतिः पञ्चाशीतिः पञ्चाशीतिः षडशीतिः षडशीतिः सप्ताशीतिः सप्ताशीतिः अष्टाशीतिः अष्टाशीतिः नवाशीतिः एकोननवतिः नवाशीतिः एकोननवतिः नवतिः नवतिः एकनवतिः एकनवतिः द्विनवतिः द्विनवतिः त्रिनवतिः त्रिनवतिः चतुर्नवतिः चतुर्नवतिः पञ्चनवतिः पञ्चनवतिः षण्णवतिः षण्णवतिः सप्तनवतिः सप्तनवतिः अष्टनवतिः अष्टनवतिः नवनवतिः एकोनशतं नवनवतिः एकोनशतं शतं शतम् ॐ श्री सरस्वत्यै नमः ॐ श्री सरस्वत्यै नमः